शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयमिदानीं द्वितीयाध्यायं पठामः। द्वितीयाध्याये दूरेण ह्यवरं कर्म बुद्धियोगाद् धनञ्जय बुद्धौ शरणमन्विच्य कृपणाः फलहेतवः इत्ययं श्लोकः ऊनपञ्चाशत्तमश्लोकः समाप्तः। तत्र किञ्चित् व्याख्या अपि कृता मया कृता। तत्र किं दृष्टमस्माभिः इत्युक्ते कर्म काम्यकर्म इति यत् उच्यते तत् कर्मयोगात् दूरेण अवरम् इति। दूरेण इत्युक्ते अतिनिकृष्टः, अतिनिकृष्टम्, अतिनिकृष्टं काम्यकर्म कर्मयोगापेक्षया इति। कर्मयोगः 90% इति चिन्तयन्तु। काम्यकर्म इति प्रायः 40% वा एवं भवति दूरेण ह्यवरम्। अतः किं करणीयम् अस्माभिः इत्युक्ते बुद्धौ शरणमन्विष्य। बुद्धौ इत्युक्ते कस्यां बुद्धौ इत्युक्ते समत्वबुद्धौ इति। समत्वबुद्धि इत्युक्ते सिद्ध्यसिद्ध्योः समौ भूत्वा, सिद्धौ वा असिद्धौ वा, जये वा पराजये वा, अस्माकं मनः समः वर्तते। कस्मात् इत्युक्ते फलाकाङ्क्षा न भवति, परन्तु अस्माकं कर्म वयं कुर्मः एव। अस्माकं कर्म यद्विहितं कर्म अस्ति तद्विहितं कर्म वयं कुर्मः एव। एवं बुद्धौ शरणमन्विच्य। शरणम् इत्युक्ते किम्? अभयप्राप्तिस्थानम् इत्यपि उक्तम्। अभयशब्दस्य व्याख्यानसमये मया भर्तृहरेः श्लोकः अपि पठितः, भोगे रोगभयं कुले च्युतिभयम् इति श्लोकः अपि किञ्चित् पठितः। सर्वं वस्तु भयान्वितं भुवि नृणां वैराग्यमेव भयं। वैराग्यम् इत्युक्ते किम्? वैराग्यम् इत्युक्ते कस्मिंश्चित् विषये रागः मास्तु। यदा रागः न वर्तते तदा द्वेषः अपि अपगच्छति एव, स्वयमेव अपगच्छति। यत्र रागः भवति तत्र यदि कश्चित् प्रतिरोधः भवति चेत् तस्य विषये अस्माकं क्रोधः अपि भवति खलु। रागः एव नास्ति इत्युक्ते क्रोधः अपि न भवति। एवं रागद्वेषौ न भवतः वैराग्ये। बुद्धौ शरणमन्विष्य कृपणाः फलहेतवः। कृपणशब्दः अपि मया व्याख्यातः। शङ्कराचार्याः उपनिषद्वाक्यं स्वीकृत्य व्याख्यातवन्तः। उपनिषद्वाक्यं यो वा एतदक्षरं गार्गी अविदित्वा अक्षरं ब्रह्म, ये जनाः अक्षरं ब्रह्म अविदित्वा ज्ञात्वा अस्मात् लोकात् गच्छन्ति ते कृपणाः इति। ते जनाः कृपणाः किमर्थं, कस्मात् इत्युक्ते ते पुनः आगच्छन्ति एकं कारणं तत्। अनन्तरं च पुनः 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 जन्म प्राप्नुवन्ति, पुनः पुनः म्रियन्ते, अनन्तरं कर्माणि कुर्वन्ति। सर्वदा पूर्णत्वभावः पूर्णत्वभावना एव न भवति तेषु। पूर्णत्वभावना इत्युक्ते अहं पूर्णः। ज्ञानी भवति चेत् ज्ञानी किं चिन्तयति? अहं ब्रह्मास्मि इत्यस्मिन् ज्ञाने इत्यस्याम् अवस्थायां सर्वदा वसति। परन्तु अत्र किं भवति? सः सर्वदा अपूर्णः एव। एतदपेक्षितम्, एतदपेक्षितम्, अन्यदपेक्षितम्, अन्यदपेक्षितं, सर्वदा अपेक्षा, अपेक्षा एव भवति। सर्वदा या काचित् वाञ्छा भवति एव तस्य मनसि। अतः अपूर्णः भवति एव। अतः दयनीयः, कृपणः, सर्वे जनाः दयनीयाः एव भवन्ति। कुतः इति चेत् वयं अस्माकं पुरुषार्थाः के इति वयं न जानीमः खलु। अत एव वयं सर्वेपि सर्वदापि ओके देवालयं गच्छामः, पूजां कुर्मः, परन्तु पुरुषार्थानां ज्ञानं नास्ति इत्यतः मोक्षपुरुषार्थः इति कश्चिद् वर्तते इत्यपि अस्माकं ज्ञानं नास्ति। अत एव वयं तत्र न प्रवृत्ताः। यदि किञ्चित् ज्ञानं भवति चेत् केचन जनाः प्रायः तेषां प्रवृत्तिः तत्रापि भवेत्, परन्तु ज्ञानं नास्ति। अस्माकं व्यवस्था एवमस्ति। इदानीम् अस्माभिः अनन्तरश्लोकः पठनीयः, बुद्धियुक्तो जहातीह इति। अस्माकं श्रीनिवासमहाशयः श्लोकं पठिष्यति। श्रीनिवासः नमस्कारः आचार्य। ॐ बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व
योगः कर्मसु कौशलम्। ओके उत्तमम्। एकः विषयः विस्मृतः मया। गतकक्ष्यायाम् एकः प्रश्नः आसीत्, कृपया प्रश्नाः पृच्छन्तु। प्रश्नः व्याकरणविषये आसीत् खलु, यो अन्विच्छ इत्यत्र इच्छा इत्यत्र इष् इति धातुः वा इति मया पुनः दृष्टं व्याकरणकोशः दृष्टः, कोशः दृष्टः, तत्र इष् इति धातुः एव। यद्यपि अहं व्याकरणे पण्डितः नास्मि, तथापि व्याकरणे प्रश्नान् पृच्छतु, मम अपि व्याकरणज्ञानं किञ्चित् दृढं भवति, अतः कृपया प्रश्नान् पृच्छन्तु। अत्र श्लोकः एवं, बुद्धियुक्तः बुद्धियुक्तः जहाति इह, जहाति इह उभे सुकृतदुष्कृते, सुकृतदुष्कृते इति एकमेव पदं, तस्माद् योगाय युज्यस्व, योगः कर्मसु कौशलम् इति पदविभागः। अत्र किम् अस्ति, वाक्यं किमस्ति? बुद्धियुक्तः, बुद्धियुक्तः इत्युक्ते बुद्धिमान्, बुद्धिमान् इत्युक्ते बुद्धिः इत्यत्र अर्थः कः इति अहं वदिष्यामि। बुद्धिमान् किं करोति? बुद्धियुक्तः इह, इह इत्युक्ते अस्मिन् जन्म ये, अस्मिन् जन्मनि एव, अस्मिन् लोके एव, इह लोके, इह इत्युक्ते वेदान्तशास्त्रे कदा कदा इह लोके अस्मिन् जन्मनि इति अर्थः स्वीकर्तव्यः। इह परम् इति, इह इत्युक्ते अयं लोकः, परं पर परलोक, पर इत्युक्ते परलोकः, स्वर्गलोकः वा अन्यः कश्चित् लोकः। बुद्धियुक्तः बुद्धिमान् किं करोति? इह, इहैव अस्मिन् लोके एव जहाति, जहाति इत्युक्ते हा धातु, ओ हाक् त्यागे इति, जहाति इत्युक्ते किं? परित्यजति, स त्यजति, त्यजति अथवा परित्यजति, परि इति केवलम् उपसर्गः एव। सः जहति, बुद्धियुक्तः जहति, किं जहति, किं जहाति, किं नाट् जहति, जहाति किं जहाति इत्युक्ते उभे सुकृतदुष्कृते, सुकृतदुष्कृते द्वे अपि, उभे इत्युक्ते द्वे, द्वे सुकृतदुष्कृते, सुकृतम् इत्युक्ते पुण्यं, सुकृतं सम्यक् कृतम् अथवा किमपि उत्तमं कार्यं कृतं, सुकृतम् इति, उत्तमकार्य उत्तमकर्मणः करणेन किं भवति इत्युक्ते सुकृतं भवति, पुण्यं भवति इति, दुष्कृतम् इत्युक्ते पापमिति। उभे सुकृतदुष्कृते, अत्र जहाति, जहाति इत्युक्ते परित्यजति। एतावत्पर्यन्तम् एकं वाक्यं, बुद्धियुक्तः इहैव उभे सुकृतदुष्कृते जहाति, उभे सुकृतदुष्कृते इति द्वितीया विभक्तौ अस्ति, उभे सुकृतदुष्कृते जहाति, सुकृतदुष्कृते पुण्यपापे जहाति, पुण्यपापे इति अत्र किं द्वितीया विभक्तौ अस्ति पुण्यपापे इति शब्दः। तस्मात् त्वया किं करणीयं? तस्मात् योगाय युज्यस्व, योगशब्देन अत्र कर्मयोग अत्र अस्मिन् अध्याये अत्र अस्मिन् सन्दर्भे योग इत्युक्ते कर्मयोगः एव, कर्मयोगः समत्वबुद्धियोगः इति उक्तं खलु पूर्वमेव, समत्वबुद्धियोगः इत्युक्तः। अनन्तरं योगाय समत्वबुद्धिरूप, समत्वबुद्धिरूपे रूप योगाय, योग इत्युक्ते किं? शङ्कराचार्याः अत्र अर्थं लिखन्ति स्वधर्माचरणाय इति लिखन्ति, स्वधर्माचरणं, स्वधर्माचरणमेव अत्र योगः, स्वधर्माचरणाय युज्यस्व, युज्यस्व इत्युक्ते अस्मिन् मार्गे, तस्मिन् मार्गे सन्नद्धो भव, तस्मिन् मार्गे त्वं प्रवृत्तो भव, सन्नद्धो भव, प्रवृत्तो भव इति, युज्यस्व तस्मिन् मार्गे गच्छ, तस्मिन् मार्गे एव यतस्व प्रयत्नं कुरु इति। तस्मात् योगाय युज्यस्व, योगः, योगः इत्युक्ते अगैन् समत्वबुद्धिः, समत्वबुद्धिः एव कर्मसु कौशलं, कर्मसु इत्युक्ते कर्मणां करणे, कर्मणां करणे किं? समत्वबुद्धिः, अस्माकं बुद्धिः, अत्र विचारणा विचारः कस्मिन् विषये अस्ति इत्युक्ते बुद्धिविषये एव। कर्म काम्यकर्म यः कुर्वाणः अस्ति सोऽपि तस्य सः कया बुद्ध्या करोति? फलाकाङ्क्षया करोति, फलाकाङ्क्षा, फलाकाङ्क्षा वर्तते तया बुद्ध्या सः करोति। ईश्वरार्पणबुद्ध्या कर्मयोगी करोति, ईश्वरार्पणबुद्ध्या कर्मयोगी करोति। अत्र बुद्धिविषये एव विचारः, बुद्धि, बुद्धिविषये एव तत्र विचारः। तस्माद् योगाय युज्यस्व, योगः कर्मसु, कर्मसु इत्युक्ते कर्मणां करणे, कौशलं, कौशलम् इत्युक्ते कुशलः, कुशलः इति वदामः खलु, कुशलं, कुशलम् इति शब्दः वयं जानीमः, कुशलम् इति शब्दं त्वं कुशली वा, भवान् कुशली वा इति पृच्छामः खलु, कुशलम् इत्युक्ते सर्वं क्षेमं किम् इति, सर्वं कुशलमेव इति वदामः।
कुशली, कुशली इत्युक्ते यः कुशल स्थितौ स्थितौ वर्तते सः यस्य कुशलं वर्तते सः कुशली इति। अत्र कौशलं, कौशलम् इत्युक्ते नैपुण्यं, कुशलस्य भावः, अयम् अहं कुशलः, अयं महाशयः उदाहरणतया गणितशास्त्रे कुशलः इति वदामि चेत्, कुशलः इत्युक्ते किं, तत्र निपुणः इति, तस्मिन् शास्त्रे एकस्मिन् शास्त्रे निपुणः कुशलः इति। कुशलशब्दः अपि किञ्चित् तत्र यदि वयं तत्र व्युत्पत्तिं पश्यामः चेत्, व्युत्पत्ति इत्युक्ते आङ्ग्लभाषायाम् एटिमालजि इति वदामः खलु, व्युत्पत्तिं पश्यामः चेत् कुशान् लाति इति कुशलः इति। पूर्वस्मिन् काले शिष्याः किं कुर्वन्ति स्म, गुरूणां कृते समिधाः आनयन्ति, अरण्यं गत्वा प्रान्त तत्र बहिः गत्वा ग्रामात् बहिः गत्वा कुशान् आनयन्ति, समिधाः आनयन्ति, किमपि अन्यत् अन्यानि वस्तूनि आनयन्ति खलु, भिक्षां प्रायः आनयन्ति। एवं कुशान् कुशानां कर्तनसमये किञ्चित् नैपुण्यम् आवश्यकं, तत्र कुशाः तीक्ष्णाः भवन्ति, यदि भवन्तः कुशान् दुष्ट, वयं सर्वे कुशान् दुष्टवन्तः इति मन्ये, कुशाः कदा कदा अर्चकाः अस्माकं गृहं प्रति पूजासमये वा पूजासमयेषु आगच्छन्ति, कुशाः आनयन्ति खलु, कुशाः किञ्चित् तीक्ष्णाः, अग्राः तीक्ष्णाः भवन्ति। यदि सम्यक् न गृह्णाति मनुष्यः अथवा छात्रः इति, सम्यक् न गृह्णामः चेत् किं भवति, अस्माकम् अङ्गुल्यः एव कर्तितानि भवन्ति, अतः तत्र किञ्चित् नैपुण्यम् अपेक्षितमस्ति, कुशानां ग्रहणसमये किञ्चित् नैपुण्यम् अपेक्षितमस्ति, अतः किञ्चित् किञ्चित् अभ्यासेन एव तत् नैपुण्यम् आगच्छति, अतः कुशान् लाति इति कुशलः इति। कुशानां ग्रहणसमये यः निपुणतया आनयति, निपुणतया तान् आनयति सः कुशलः इति। अत्र कौशलं, कौशलम् इत्युक्ते नैपुण्यं, कुशलस्य भावः कौशलम् इति, नैपुण्यं योगः एव कर्मसु नैपुण्यं, कौशलं स्मार्ट्नेस्, आङ्ग्लभाषायां स्मार्ट्नेस् इति वक्तुं शक्नुमः। प्रथमशब्दः अपि बुद्धियुक्तो जहातीह इत्यत्रापि बुद्धियुक्तः, समत्वबुद्धियुक्तः इत्युक्ते स्मार्ट् पर्सन् इति। स्मार्ट् पर्सन् किं करोति, कार्यं करोति अथवा कर्माणि करोति, परन्तु कर्मफलं न प्राप्नोति, कर्मफलं न प्राप्नोति, सुखदुःखे पुण्यपापे जहाति, पुण्यपापे द्वावपि द्वे अपि जहाति इति। तत्र किम्, तत्र श्लोकस्य स्थूलरूपेण अर्थः, अत्र किं द्रष्टव्यम् इत्युक्ते बुद्धियुक्तः इत्यत्र किं, कर्मयोगबुद्धियुक्तः, कर्मयोगबुद्धियुक्तः किं करोति, अत्र अस्मिन् अध्याये बुद्धि इत्युक्ते व्याख्याकारैः द्विविध इति न, किं द्वे किं कक्ष्याः तत्र निर्दिष्टाः। कक्ष्याः इत्युक्ते प्रथमकक्ष्या साधनावस्था, साधनावस्था इत्युक्ते कर्मयोगः साधनावस्था, अस्माकं साधनावस्था, साधन वयं साधनमार्गे स्मः, अतः साधनावस्थायां किम्, अस्माभिः कर्मयोगः अनुष्ठातव्यः प्रथमसोपानः, साधकाय प्रथमसोपानः, प्रथमसोपानः कर्मयोगः इति। तावत्पर्यन्तं काम्यं कर्म कृतवान्, तावत्पर्यन्तं किमपि काम्यं कर्म कृतवान्, निषिद्धं कर्म त्यक्तवान्, निषिद्धकर्मणः प्रसक्तिः एव नास्ति अत्र, निषिद्धकर्मणः प्रसक्तिः एव नास्ति, प्रायश्चित्तस्यापि प्रसक्तिः नास्ति, अत्र तूष्णीं काम्यकर्मणां त्यागः एव, काम्यकर्माणि त्यजति, अनन्तरञ्च स्वधर्मे प्रवृत्तो भवति, विहितकर्मणि प्रवृत्तो भवति, कर्णात् कर्मे स्वकर्मणि, स्वधर्मे प्रवृत्तो भवति अथवा विहितकर्मणि प्रवृत्तो भवति। विहितकर्म इत्युक्ते किं, नित्यनैमित्तिककर्म, कर्मसु नित्यं कर्म, क्षत्रियाय युद्धमपि नित्यं कर्म, नित्यकर्म इत्युक्ते न केवलं सन्ध्यावन्दनं पञ्चमहायज्ञाः इत्यादीनि, परन्तु युद्धमपि, क्षत्रियाय युद्धमपि किं नित्यकर्म भवति। एवं नित्यकर्म करोति सः, सः किं, तस्य किं भवति इत्युक्ते अस्मिन् जन्मनि यत् यत् कर्म करोति तस्य फलं स प्राप्नोति, तस्य फलं वा पुण्यं वा पापं वा न प्राप्नोति, परन्तु किं भवति,
तत्र सञ्चितकर्म भवति एव। सञ्चितकर्म कदा गच्छति इत्युक्ते यदा सः कर्मयोगी द्वितीयकक्षायां प्रविशति। प्रथमकक्षायां सः केवलं कर्मयोगे एव अस्ति। तद् अतीत्य सा तां कक्षाम् अतीत्य यदा सः कर्मयोगात् अतीत्य यदा सः ज्ञानयोगं प्रविशति, कर्मयोगस्य फलं किम् इत्युक्ते कर्मयोगस्यापि फलं किञ्चित् वर्तते, कर्मफलं न वर्तते परन्तु कर्मयोगस्य फलं वर्तते। एतद् ज्ञातव्यम् अस्माभिः। कर्मयोगी यत् कर्म करोति कर्मणः फलं न वर्तते परन्तु कर्मयोगबुद्धेः फलं वर्तते। किम् इत्युक्ते चित्तशुद्धिः। कर्मयोगेन किं प्राप्नोति मनुष्यः इत्युक्ते चित्तशुद्धिं प्राप्नोति। चित्तशुद्धिः समत्वबुद्धिः, समत्वबुद्धिः चित्तशुद्धिं प्राप्नोति, किञ्चित् वैराग्यभावना वर्धते, सः ज्ञाननिष्ठायां योग्यतां प्राप्नोति इति पूर्वं दृष्टमस्माभिः। सिद्धि इति शब्दस्य शङ्कराचार्यैः अर्थः दत्तः खलु, ज्ञाननिष्ठा योग्यता इत्येव सिद्धिः। यदा ज्ञाननिष्ठा योग्यतां प्राप्नोति, ज्ञाननिष्ठाम् अपि तत्र सिद्धिं प्राप्नोति तत्रापि, तदा किं भवति, तदा सञ्चितकर्मापि क्षीयते, समग्रं सञ्चितं कर्म क्षीयते एव। ज्ञानाग्नौ दग्धं भवति इति अग्रे वक्ष्यति। अतः अत्र कक्षाद्वयं वर्तते। प्रथमकक्ष्यायां कर्मयोगे किं करोति, अस्मिन् जन्मनि प्राप्तव्यानि पुण्यानि वा पापानि वा जहाति। अनन्तरं ज्ञानमार्गे प्रविशति चेत् किं भवति, ज्ञानमार्गे प्रविश्य सञ्चितकर्मणः अपि नाशनं करोति सः। अत एव बुद्धियुक्तः इति उक्तं। बुद्धियुक्तः प्रथमसोपाने कर्ममार्गे वसति, द्वितीयसोपाने ज्ञानमार्गे प्रविश्य सुकृतदुष्कृते सम्पूर्णतया विनाशनं करोति इति अत्र अस्माभिः ज्ञातव्यः। तस्मात् इत्युक्ते यतः समत्वबुद्धिः कर्माणि नाशयति, समत्वबुद्धिः कर्माणि नाशयति इत्यतः अस्माभिः न अत्र त्वया त्वं योगाय इत्युक्ते स्वधर्माचरणाय इति श्रीकृष्णः शङ्कराचार्यः वदन्ति। स्वधर्माचरणाय, स्वधर्मः इति किमपि वा भवतु, स्वधर्मः इत्युक्ते मम गुरुः तत्त्वविदानन्दस्वामी महाशयः उदाहरणं ददति। स्वकर्म इत्युक्ते अस्माभिः न चिन्तनीयं, मम कर्म एतत् जुगुप्सितं कर्म खलु, जुगुप्सितं कर्म कृत्वा किं प्राप्नोमि इति न चिन्तनीयमिति। उदाहरणतया किम् एका कथा वर्तते महाभारते, एका कथा धर्मव्याधस्य कथां वयं जानीमः खलु। धर्मव्याधः किं करोति, सः केवलं मांसविक्रयणं करोति, मांसं प्रायः क्रीणाति परन्तु अनन्तरं च विक्रयणं करोति। तस्य सः ईश्वरार्पणबुद्ध्या वा स्वकर्म स्वधर्म इति वा सः स्वधर्मं निर्वर्तयति। अनन्तरं च गृहे पितॄणां सेवां करोति, एवं सः तस्य व्यवहारः वर्तते। तस्य समीपं कः गच्छति, कौशिकः इति वेदपण्डितः गच्छति। वेदपण्डितः कस्मात् गच्छति इत्युक्ते धर्मविषये ज्ञातुं, धर्मः कः इति धर्मविषये ज्ञातुं तत्र गच्छति। अनन्तरं च धर्मान् अपि जानाति तत्समीपात्, धर्मविषयान् अपि जानाति, सः स्वकर्म करोति, स्वधर्मं करोति। अतः अस्माभिः न चिन्तनीयं, तत्त्वविदानन्दस्वामिनः वदन्ति यः कश्चित् वयं कदाचित् देवालयं गच्छामः चेत् किं पश्यामः, अर्चकः सर्वदा देवस्य समीपे एव वर्तते। उदाहरणतया तत्र किं तिरुपति स्थले वा तिरुमलस्थले वा पुण्यस्थले अर्चकाः सर्वदा तत्रैव वर्तन्ते। ओ ते अवश्यं स्वर्गं गच्छेयुः इति न, तेषु अपि रागद्वेषौ स्तः एव, तेषु अपि रागद्वेषौ स्तः एव, ते अपि बहिः आगत्य न्यूस् पेपर् स्टेट्मेण्ट्स् अपि ददति, एवं ते अवश्यं स्वर्गं गच्छेयुः इति नास्ति इति ज्ञातव्यमिति स्वामिनः वदन्ति। परन्तु यः कश्चित्
किमपि वा कर्म भवतु तत् न्यूनम् इति न मन्तव्यं, किमपि वा कर्म भवतु, मांसविक्रयणं वा मत्स्यानां विक्रयणं वा किमपि कर्म वा, तत्र अस्माकं स्वधर्मः चेत् स्वधर्मः आचरणीयः, स्वधर्मः न्यून इदं न्यूनम् इति अथवा इदम् अतीव निकृष्टम् इति अस्माभिः न चिन्तनीयम्। अत्र अस्मि अर्जुनः अपि युद्धविषये एवमेव चिन्तयति, युद्धम् अतीव निकृष्टम् इति। न कुन्ती अपि महाभारते तत्र तत्र वदति, अहो अस्माकं क्षत्रियाणां दौर्भाग्यं, ब्राह्मणाः अतीव तेषां जन्म अतीव सुलभमस्ति, तेषां कर्म अतीव सुलभमस्ति, वयमत्र युद्धं कर्तुं तत्र नियुक्ताः, धिक् अस्माकम् इति सा वदति। एवम् अत्र न्यूनता मास्तु इति अत्र अस्माभिः ज्ञातव्यमस्ति। उभयेषु कृतदुष्कृते तस्मात् योगाय युज्यस्व, युज्यस्व, युज् धातु अगेन्, युज् इत्युक्ते युजुरि योगे, तत्र घटस्व, तत्र घटस्व, तस्मिन् मार्गे प्रवृत्तिः भवतु, भवतु तव इति। अनन्तरं च सा योगः कर्मसु कौशलम्, योगः कर्मसु कौशलम्, योगः योग अगेन् पुनः समत्वबुद्धिः, कर्मयोगः इत्येव, समत्वबुद्धिः एव, कर्मसु कौशलम्, कौशलम् इत्युक्ते नैपुण्यं। तत्र किं नैपुण्यम् इत्युक्ते किं, किमत्र नैपुण्यम् इत्युक्ते कर्मणां फलं किं, कर्माणि सामान्यतया किं कुर्वन्ति, कर्माणि मनुष्यं बध्नन्ति, कर्माणि मनुष्यं बध्नन्ति, परन्तु अत्र किं बन्धनं न प्राप्नोति। अनन्तरं प्रत्युत, प्रत्युत मीन्स् इन्स्टेड् आफ् दट्, प्रत्युत किं प्राप्नोति, चित्तशुद्धिं प्राप्नोति, ज्ञाननिष्ठा योग्यतां प्राप्नोति। बन्धकारणानि अपि कर्माणि, बन्धकारणानि अपि कर्माणि, बन्धनं न ददति, परन्तु किं ददति चित्ते, चित्तशुद्धिं ददति, ज्ञानयोग्यता ज्ञाननिष्ठा योग्यतां ददति। अतः तदेव कौशलं, शङ्कराचार्याः अपि लिखन्ति तद्धि कौशलं यत् इति किञ्चित् लिखति, एवं तदेव कौशलं, तदेव कौशलं, किं बन्धनं प्राप्तुं तत्र गतवान्। बन्ध प्रायः यः कश्चित् हीरो सिनेमा अपि वयं सिनेमासु अपि वयं पश्यामः खलु, हीरो तत्र राजसमीपं पश्यति, बन्धनं प्राप्नोति वा इति कश्चित् शङ्का भवति प्रेक्षकाणां मनसि, परन्तु बन्धनं न प्राप्नोति परन्तु राजकुमारीं प्राप्नोति, एवं पश्यामः खलु चलनचित्रेषु वयम्। एवमेव अत्रापि कर्मयोगिनः स्थितिः, कर्मयोगिनः स्थितिः कीदृशी, कीदृशी इत्युक्ते कर्मण कर्माणि करोति, बन्धनं न प्राप्नोति, प्रत्युत किं चित्तशुद्धिं प्राप्नोति, ज्ञाननिष्ठा योग्यतां प्राप्नोति, तदेव कौशलम् इति, तदेव कौशलं, तदेव तस्य नैपुण्यम् इति अत्र अस्माभिः तत्र ज्ञातव्यम्। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व, योगः कर्मसु कौशलम् इति तत्र। किम् अन्यत् अर्थं वर्तते वा, न, ओके। अनन्तरश्लोकः श्रीनिवासः पठति वा? यस् सर्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्। अयमपि अतीव सुन्दरश्लोकः। अत्र कर्मजं बुद्धियुक्ता हि, बुद्धियुक्ता इत्युक्ते बुद्धियुक्ताः, पूर्वस्मिन् श्लोके बुद्धियुक्ताः इति शब्दः उक्त, बुद्धियुक्तः इति किम् एकवचने उक्तः, अत्र बहुवचने बुद्धियुक्ताः, कर्मजं बुद्धियुक्ताः हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः इति एकमेव पदं, जन्मबन्धविनिर्मुक्ताः इति समासः, जन्मबन्धविनिर्मुक्ताः पदं गच्छन्ति अनामयम्, पदं गच्छन्ति अनामयम् इति पदविभागः। अत्र वाक्यानि कानि, कति वाक्यानि सन्ति इत्युक्ते एकमेव वाक्यं, श्लोकं सर्वमपि एकमेव, श्लोकः सर्वमपि एकं, सर्वः अपि एकमेव वाक्यम्। अत्र किं कर्मजं फलं त्यक्त्वा इति, कर्मजम् इति शब्दः फलम् इत्यनेन योक्तव्यः, फलम् इत्यनेन, यद्यपि कर्मजम् अनन्तरमेव फलम् इति नास्ति, कर्मजं फलं त्यक्त्वा इति वाक्यं खलु, अनन्तरमेव न भवति, श्लोकेषु
पदानां निवेशनं किञ्चित् अन्यरीत्या भवति, छन्दो छन्दस् छन्दोनुसारेण छन्द छन्दः वर्तते खलु शब्द श्लोके श्लोके अनुष्टुप् श्लोके छन्दः वर्तते, सर्वे सर्वेषु श्लोकेषु छन्दः छन्दस् वर्तते छन्दः वर्तते एव, तत्र छन्दसः अनुगुण्येन तत्र शब्दानां किञ्चिदिव निवेशनं भवति, इतस्ततः निवेशनं भवति, परन्तु अस्माभिः किं करणीयम् इत्युक्ते अत एव अन्वयः इति वर्तते खलु, अन्वयम् अस्माभिः करणीयं। कर्मजं फलं त्यक्त्वा अत्र कर्ता कः इत्युक्ते कर्तृशब्दः कः इत्युक्ते बुद्धियुक्ताः, बुद्धियुक्ताः हि हि शब्देन यस्मात् हि यस्मात् पूर्व पूर्वश्लोके पूर्वश्लोके उक्तः खलु योगः कर्मसु कौशलम् इत्युक्तं, योगः कर्मसु कौशलं तस्मात् यस्मात् योगः कर्मसु कौशलं तस्मात् बुद्धियुक्ताः मनीषिणः किं कुर्वन्ति, बुद्धियुक्ताः मनीषिणः इति कर्तृशब्दं, बुद्धियुक्ताः इति कर्तृशब्दं, मनीषिणः इति किं विशेषणरूपेण स्वीकर्तुं शक्नुमः, बुद्धियुक्ताः जनाः कर्मजं फलं त्यक्त्वा मनीषिणः भवन्ति इत्यपि स्वीकर्तुं शक्नुमः, द्विविधमपि, बुद्धियुक्ताः मनीषिणः कर्मजं फलं त्यक्त्वा जन्मबन्धविनिर्मुक्ताः भूत्वा पदं गच्छन्ति अनामयम् इति स्वीकर्तुं शक्नुमः। अन्यथा कर्मजं बुद्धि कर्मजं फलं त्यक्त्वा मनीषिणः भूत्वा इत्यपि, भूत्वा इति किञ्चित् अध्याहारः करणीयः, कर्म बुद्धियुक्ता मनीषिणः, बुद्धियुक्ताः इत्युक्ते किं समत्वबुद्धियुक्ताः इत्येव अर्थः, समत्वबुद्धियुक्ताः कर्मयोगबुद्धियुक्ताः, तेन् ते किं कुर्वन्ति, कर्मजम् इत्युक्ते कर्मजं कर्मणा जातम् अथवा कर्मभ्यः जातं, कर्मभ्यः जातम् उत्पन्नं फलं किं जन्म पुनर्जन्म पुण्यं पापम् इत्यादीनि तत्सर्वमपि अस्माभिः दृष्टं खलु, तत्सर्वमपि त्यक्त्वा परित्यज्य, परित्यज्य इत्युक्ते स्वेच्छया स्वेच्छया परित्यजन्ति, कर्तृत्वं बुद्धिः वर्तते एव, कर्तृत्वम् इत्युक्ते अहं कर्ता इति भावना वर्तते एव, अहं कर्ता इति भावना न भवति चेत् सः ज्ञानी एव, अहं कर्ता इति न चिन्तयति चेत्, अहं ब्रह्म इति चिन्तयति चेत् सः ज्ञानी एव, ज्ञानदशायां तद् तत्र युज्यते, परन्तु कर्मयोगिविषये किम्, अहं कर्ता इति भावना वर्तते एव, परन्तु कर्मफलं नेच्छामि, कर्मफलं त्यजति सः, एवं स्वेच्छया त्यजति, कर्मजं कर्मजं फलं त्यक्त्वा मनीषिणः मनीषिणः भूत्वा इति उत्तमः अन्वयः इति मन्ये, मनीषिणः भूत्वा बुद्धियुक्ताः मनीषिणः इति, मनीषिणः इति विशेषणशब्दं विशेषणशब्दरूपेण अस्वीकृत्य न स्वीकृत्य मनीषिणः भूत्वा इति स्वीकरणे स्वारस्यं वर्तते इति मम चिन्तनं, कर्मजं फलं त्यक्त्वा मनीषिणः भूत्वा, मनीषी इति शब्दस्य अर्थः कः, मनीषिणः इति किं बहुवचनं, मनीषी मनीषा इत्युक्ते किं, मनीषा इत्युक्ते बुद्धिर्मनीषा धिषण इति अमरकोशं वदति, अमरकोशः वदति खलु बुद्धिर्मनीषा धिषण इति, मनीषि मनसः निग्रहण, मनीषा इष इष इति धातुः, इच्छा शब्दे यः धातुः वर्तते स एव धातुः अत्रापि, मनीष इत्युक्ते मनसः निग्रहणं, मनसः निग्रहणे समर्थाः ते भवन्ति इति, मनीषा मनोनिग्रहणसामर्थ्यं तदेव सा एव बुद्धिः खलु, बुद्धिः इत्युक्ते बुद्धिः इति सारथिः खलु, इन्द्रियाणि हयानाहु, इन्द्रियाणि किं कुर्वन्ति, हयाः अश्वाहवत् चालयन्ति मनुष्यरथं चालय मनुष्यरथं चालयन्ति, तत्र कः तत्र सारथिं, बुद्धिं तु सारथिं बुद्धिः इति वदन्ति, अग्रे अपि वयमपि पश्या द्रक्ष्यामः अग्रे, बुद्धि बुद्धि इति सारथिरूपेण हयान् हयानां नियन्त्रणं करोति, हयानां नियन्त्रणम् अश्वानां नियन्त्रणं करोति, अथवा हया अश्वाः तत्र ततस्ततः इतर इतस्ततः गत्वा अस्मान् गर्ते पातयन्ति, अतः अश्वानां निग्रहणं करणीयम्, अतः मनीषा इत्युक्ते मनोनिग्रहणसामर्थ्यं, मनोनिग्रहणसामर्थ्यं यस्य अस्ति अथवा मनीषा यस्य अस्ति स मनीषी, केचित् जनाः वदन्ति मनी प्लस् षी इस् मनीषी इति केचन जनाः वदन्ति, अत्र न योक्तव्यः सः व्युत्पत्तिः सा व्युत्पत्तिः अत्र न स्वीकर्तव्यः, मनीषा इत्युक्ते मनसः निग्रहणसामर्थ्यं यस्य अस्ति स मनीषी, मनीषिणः इति बहुवचनशब्दः,
मनीषिणो भूत्वा बुद्धियुक्ताः कर्मजं फलं त्यक्त्वा मनीषिणो भूत्वा किं कुर्वन्ति जन्म बंध विमुक्ताः जन्म बंध इति इत्येव एकः समासः जन्म एव बंधः इति स्वीकर्तुं या जन्म एव बंधः जन्म एव बंधः तस्मात् बंधात् विनिर्मुक्ताः तस्मात् बंधात् विनिर्मुक्ताः इति जन्म बंधात् विनिर्मुक्ताः कथं कर्मयोगेण चित्तशुद्धिः भवति चित्तशुद्धि द्वारा सः ज्ञाननिष्ठा योग्यतां प्राप्नोति योग्यतां प्राप्य आत्मज्ञानम् अथवा आत्मतत्त्वं जानाति आत्मतत्त्व ग्रहणेन आत्मतत्त्व ज्ञानेन किं भवति इत्युक्ते तस्य कर्माणि सर्वाण्यपि दग्धानि भवन्ति एवं कर्माणि सर्वाणि दग्धानि भवन्ति चेत् किं जन्मबन्धात् विमुच्यते एव जन्मबन्धात् सः विमुक्तो भवति कर्म जन्मबन्धविनिर्मुक्ताः पदं गच्छन्ति अनामयम् अत्र अनामयः इति शब्दः तत्र किञ्चित् व्याख्यातव्यः पदं प्रथमं पदम् इत्युक्ते पदं शब्दस्य वाक्ये पदानि सन्ति इति तदपि पदमेव वाक्ये अनेकानि पदानि मिलित्वा एकं वाक्यं निर्मान्ति खलु पदम् इति एकः अर्थः पदम् इत्युक्ते स्थानम् इति कदा कदा पदवीम् इति पश्यामः वदामः खलु पदवीं मुख्यमन्त्रिपदवीं आरूढवान् अथवा MLA पदवीम् आरूढवान् इति वदामः मुख्यमन्त्रिपदवीम् आरोढुम् अनेकानि प्रयत्नानि करोति बहु धनं व्ययं बहु धनस्य व्ययं करोति धनं व्ययीकृत्य मनुष्यान् सम्पादयित्वा किं सपोर्टर्स् इति सम्पादयित्वा तान् सर्वान् सम्पादयित्वा सः किञ्चित् मन्त्री भवति वा चीफ् मिनिस्टर् भवति वा किमपि भवति सा पदवी इति पदम् इत्युक्ते पदवी इत्यपि कदा कदा वदामः पदम् एवमेव पदम् इत्युक्ते पदचिह्नम् इति पदचिह्नम् अरण्य यदा वयम् अरण्यमार्गे गच्छामः तदा मृगाणां पदचिह्नानि भवन्ति इति पदचिह्नानि पदम् इत्युक्ते फुट् इत्यपि तत् एकं सः अपि अर्थः एवम् अनेकाः अर्थाः भवेयुः अत्र पदम् इत्युक्ते स्थानम् इति अत्र अस्माभिः चिन्ता एकः विषयः ज्ञातव्यः मोक्षः इति यदुच्यते वेदान्तशास्त्रे सः कश्चित् सः किञ्चित् स्थानं नास्ति किञ्चित् स्थानं नास्ति केवलं ज्ञानमेव अस्मा किं भवति ज्ञानादेव ओ अहम् इदानीं मोक्षे अस्मि इति साक्षात् मुक्तो भवति यदा तस्य अहमेव अहं ब्रह्मास्मि इति ज्ञानं भवति ज्ञानं जायते तस्य मनसि तदानीं मुक्तो भवति तत्र मोक्षः अन्यत्र नास्ति किमपि कुत्रापि गन्तव्यं नास्ति शङ्कराचार्याः अन्यत्र वदन्ति गतिः इत्येव अवगतिरेव गतिः इति तत्र कठोपनिषद् भाष्ये वदन्ति अवगतिः इत्युक्ते अवगाहनं ज्ञानम् एवं ज्ञानमेव यदा गुरुः तत्त्वमसि इति वदति वेदान्तशास्त्राणाम् अध्ययनेन चित्तशुद्धि प्रथमं चित्तशुद्धिः प्राप्तव्या चित्तशुद्धिः नास्ति चेत् किमपि न भवति केवलं तूष्णीं शास्त्रज्ञानेन किमपि प्रयोजनं न भवति चित्तशुद्धिः इति एकः पक्षः वैराग्यमिति अन्यः पक्षः चित्तशुद्धिः वैराग्यमिति एकः पक्षः ज्ञानम् अन्यत्र वैराग्यबोधौ पुरुषस्य पक्षिवत् इति श्लोकः वर्तते तत्र विवेकचूडामण्याम् एवं चित्तशुद्धिः एकत्र ज्ञानमेकत्र द्वयोः साधनेन सः मोक्षप्रासादम् आरोढुं शक्नोति इति तत्र वर्तते श्लोके एवं पदम् इत्युक्ते तत्र गम्यस्थानम् इति किञ्चित् स्थानं नास्ति केवलं किम् एवं तत्र रूपकरूपेण तत्र रूपकम् इत्युक्ते मेटफर् फिगरेटिव् इति वदामः खलु आङ्ग्लभाषायां फिगरेटिव् इति वदन्ति खलु एवम् अर्थः स्वीकर्तव्यः तत्र पदमिति स्थानं कुत्रचित् गमनीयं ग्रामं गच्छामि इति वत् ग्रामप्राप्तिवत् मोक्षः इति कश्चित् किमपि प्राप्तव्यं वस्तु नास्ति प्राप्तव्यः नास्ति अस्मासु सर्वदा वर्तते एव वयं तत् न जानीमः इति एवम् अग्रे वेदान्तशास्त्रे वदन्ति ज्ञास्यामः शनैः इदानीं समयः समाप्तः इति मन्ये अग्रिमकक्षायामपि इममेव श्लोकं किञ्चित् पश्यामः
अत्र प्रश्नाः सन्ति वा धन्यवादः आचार्य अनंत पद्मनाभन जी इज आस्किंग कैन वी प्लीज आल्सो गेट इन्फॉर्मेशन ऑन आर्ष प्रयोग आर्ष प्रयोग प्रयोग आर्ष प्रयोग कुत्र वेद अत्र अत्र आर्ष प्रयोग कुत्र अस्ति भगवद गीतायां आर्ष प्रयोग के कुत्र अस्ति मया झटिति न स्मृतिपथम् आगच्छति आर्ष प्रयोग कुत्रचित् स्यात् अहम् झटिति मम स्मृतिपथं स्मृतिपथे नास्ति अत्र अत्र तु आर्षप्रयोगाः सन्ति सामान्य संस्कृतमेव आर्षप्रयोगः इत्युक्ते व्याकरणविधिम् उत्सृज्य व्याकरणविधि व्याकरणनियमान् उत्सृज्य यः कश्चित् यत्र कुत्रचित् किञ्चित् प्रयोगः वर्तते चेत् इदम् अयम् आर्षप्रयोगः इति वदामः अत्र आर्षप्रयोगाः कुत्र सन्ति सामान्य संस्कृतमेव इदं क्लासिकल् सान्स्क्रिट् वैदिक सान्स्क्रिट् इति विभागः खलु अत्र वैदिक सान्स्क्रिट् नास्ति तत्र तत्र आर्षप्रयोगाः भवन्ति परन्तु अत्र एतावत्पर्यन्तम् आर्षप्रयोगाः प्रायः न दृष्टाः अस्माभिः इति मन्ये कन् यू कम् प्लीस् एलाबरेट् प्लीस् इन् द मीन् टैम् विल् टेक् वन् मोर् क्वेश्चन् कल्याण दासिका जी आस्किंग हरि ओम व्हाट इज द डिफरेंस बिटवीन तस्मात एंड तस्माद द लास्ट लेटर इज डिफरेंट इन श्लोका 2.50 नकश्चित भेदः नकश्चित विशेषः तस्मात अनंतरं दकारः आगच्छति वा तकारः एव तिष्ठति वा इति तस्मात कर्तव्यं इति वदामः चेत् तस्मात कर्तव्यं इति ता एव भविष्यति तस्माद् योगाय तस्माद् भवान् अनंतर शब्दः किं भवति अनंतरवर्णः किं भवति इति तत् पुरस्कृत्य अनंतरवर्णम् अनंतरवर्णः किं भवति इति पुरस्कृत्य तकारः वा दकारः वा भवति तत्र अर्थविषये भेदः न कश्चित् अस्ति तस्मात् तस्माद् द्वयोः भेदः नास्ति एव That's all for today, sir. Thank you so much. हरि ओम् तत्सत्